श्रीवर्जना सक्कभूता शनि चालीसा संस्कृत भजन शनिदेव स्तोत्रः। जय गणेश गिरिजासुतं मङ्गलकर्णकृपालं दीनानां दुःखदूरं करोतु नाथ निहालम्। जय जय श्री शनिदेव प्रभो शृणु विनय महाराज करोतु कृपा रवितनय रक्षतु जनकीलाज। जयति जयति शनिदेव दयालः भक्तजनानां करोतु प्रतिपालः। चतुर्भुज श्याम तनु विराजः शिरसि रत्नमुकुटः सुभाजः। विशालः परमः मनोहर भालः टेढ दृष्टि भ्रुकुटि विकरालः। कुण्डलयुग्मं श्रवणे विराज हृदि माल्या मुक्तामणि साजे गदा त्रिशूल कुठारधरः पलक्षणे करोतु संहारः। पिङ्गल कृष्ण छायानन्दन यमः गुणस्थरौद्रः दुःखभञ्जन। सौरी मन्दः शने दशनाम भानुपुत्र पूज्यः सर्वकाम। यस्य कृपया प्रसन्नो भवति रङ्कहरावः क्षणेन भवति। पर्वतं तृणं करोति नयनेन तृणं पर्वतं करोति क्षणनेन। रामं वनं राज्यं दत्तवान् कैकेयीमति हरिलीनवान्। पाताल सागरं डुबावितवान् लङ्कां दग्ध्वा स्मरणं करितवान्। हनुमानं प्रसादं दत्तवान् प्रभुरक्षितं बडिबाणं करितवान्। पाण्डवानां कृपया प्रसन्नः द्रौपदी लज्जान् रक्षितवान्। वेदपुराणशास्त्रं गायतः शनिमहिमा बारम्बारं गायतः। नारद शारदादिमुनयः भक्तहितं करि उपायं दत्तवन्तः। शनि चालीसा पाठं करोतु शनि कृपा भवति तस्मै सः। पाठेन सुख सम्पत्ति भवति दुःखदूरं सुखं भरति। श्रद्धया यः गायति सम्यक् शनि कृपा तस्मै बरसति। पाठेन शनि चालीसा मनोहरं कार्यं भवेत् सुख शान्ति सम्पत्तिं लभेत्।